गणेशाय नमः। अथ पापप्रशमन विष्णुस्तोत्रम्। पुलस्त्य उवाच। नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्ता महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियूधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते सुपुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्गविभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसि महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसम्भव। विश्वरूप नमस्तेऽस्तु तत्तो विश्वं भूदिदं। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्त्रा दोर्दण्डाशायुधा नृपा पार्श्वाद्विशस्योर्युगाञ्जाताः शूद्राश्च पादतः। नेत्राद्भानुर्भूतुभ्यां पद्भ्यां भूः स्रोतयोर्दिशः नाभ्या ह्यभूतन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः सम्भवत् कामाद् ब्रह्मा पितामहः क्रोधात् त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत। इदाग्निं वदनात्तुभ्यां पशवो मलसम्भवा औषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओङ्कारस्त्वं वषट्कारो वषट्त्वं च स्वधा सुधा स्वाहाकार नमस्तुभ्यां अन्धकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिनी सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादि ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोधश्च बोधस्त्वं च नमोऽस्तु ते। होता होमस्य हव्यं च हूयमानस्य हव्यवाट् पाता पोता च पूतस्य पावनीयस्य ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्न्यो विश्वधार्यसि। सृक्स्रवो परधामासि कपालो लोखलो रणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधो त्रिधा। यज्ञस्त्वं यज्ञमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञात्वा ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगस्य योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः स्वर्गस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडा सस्त्वं पशुः पशुवाह्यसि। गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्राकेन्दुरूपवान्। द्वादशारोऽथ षणाभिस्त्रिव्यूहो द्युगस्तथा कालचक्रो भवानीषु नमस्ते पुरुषोत्तमा। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्येस्त्वं नमोऽस्तु ते। अश्ववक्त्रो महामेधा शम्भुः शुक्रः प्रभञ्जनः मित्रावर्णमूर्तिस्त्वमूर्तिरनघः परः। प्राङ्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्धकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उत्पातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुनि। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके। उपशान्तस्तथा जातु रुद्रः पापवशात् ततः। एतत्पवित्रं त्रिपुरत्नभाषितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरे प्रसिद्धैः। पुलस्त्य उवाच नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियुधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते सुपुरुष्टुता। बहुकल्प महाकल्प नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्द प्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेऽस्तु। तत्तो विश्वं भूदिदां न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः स्कन्दपत्राङ्कुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्त्रा दोर्दण्डाशायुधा नृपा पार्श्वाद्विशस्योर्युगाञ्जाताः शूद्राश्च पादतः नेत्राद्भानुर्भूतुभ्यां पद्भ्यां भूः स्रोतयोर्दिशः नाभ्या ह्यभूदन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः सम्भवत् कामाद् ब्रह्मा पितामहः क्रोधात् त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत इदाग्निं वदनात्तुभ्यां पशवो मलसम्भवा औषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओङ्कारस्त्वं वषट्कारो वषट्त्वं च स्वधा सुधा स्वाहाकार नमस्तुभ्यां अन्धकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुषा यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिनी सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादि ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोधश्च बोधस्त्वं च नमोऽस्तु ते। होता होमस्य हव्यं च हूयमानस्य हव्यवाट् पाता पोता च पूतस्य पावनीयस्य ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्न्यो विश्वधार्यसि। सृक्स्रवोपरधामासि कपालो लोखलो रणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधो त्रिधा यज्ञस्त्वं यज्ञमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञात्वा ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगस्य योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः स्वर्गस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडा सस्त्वं पशुः पशुवाह्यसि गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्राकेन्दुरूपवान् द्वादशारोऽथ षणाभिस्त्रिव्यूहो द्युगस्तथा कालचक्रो भवानीषु नमस्ते पुरुषोत्तमा। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्येस्त्वं नमोऽस्तु ते। अश्ववक्त्रो महामेधा शम्भुः शुक्रः प्रभञ्जनः मित्रावर्णमूर्तिस्त्वमूर्तिरनघः परः प्राङ्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्धकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उत्पातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं। वाराणस्यां पुरा मुनि। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे शीतोदके उपशान्तस्तथा जातु रुद्रः पापवशात् ततः। एतत्पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरे प्रसिद्धैः। पुलस्त्य उवाच नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियुधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते सुपुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्गविभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदां न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्त्रा दोर्दण्डाशायुधा नृपा पार्श्वाद्विशस्योर्युगाञ्जाताः शूद्राश्च पादतः नेत्राद्भानुर्भूतुभ्यां पद्भ्यां भूः स्रोतयोर्दिशः नाभ्या ह्यभूतन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः सम्भवत् कामाद् ब्रह्मा पितामहः क्रोधात् त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत इदाग्निं वदनात्तुभ्यां पशवो मलसम्भवा औषध्यो श्रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओङ्कारस्त्वं वषट्कारो वषट्त्वं च स्वधा सुधा स्वाहाकार नमस्तुभ्यां अन्धकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुषा यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिनी सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादि ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोधश्च बोधस्त्वं च नमोऽस्तु ते। होता होमस्य हव्यं च हूयमानस्य हव्यवाट् पाता पोता च पूतस्य पावनीयस्य ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्न्यो विश्वधार्यसि। सृक्स्रवोपरधामासि कपालो लोखलो रणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधो त्रिधा यज्ञस्त्वं यज्ञमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञात्वा ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगस्य योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः स्वर्गस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडा सस्त्वं पशुः पशुवाह्यसि गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्राकेन्दुरूपवान् द्वादशारो अथ षणाभिस्त्रिव्यूहो द्युगस्तथा कालचक्रो भवानीषु नमस्ते पुरुषोत्तमा। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्येस्त्वं नमोऽस्तु ते। अश्ववक्त्रो महामेधा शम्भुः शुक्रः प्रभञ्जनः मित्रावर्णमूर्तिस्त्वमूर्तिरनघः परः प्राङ्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्धकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उत्पातकः तथा अनीशः सर्वपापेभ्यस्। त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुनि। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातु रुद्रः पापवशात् ततः। एतत्पवित्रं त्रिपुरग्नभाषितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरे प्रसिद्धैः। पुलस्त्य उवाच नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते सुपुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्दप्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय। सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव। विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदं। न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः। स्कन्दपत्राङ्गकुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मन् स्कन्धस्ते क्षत्रिया प्रभो। वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्त्रा दोर्दण्डाशायुधा नृपा। पार्श्वाद्विशस्योर्युगाञ्जाताः शूद्राश्च पादतः। नेत्राद्भानुर्भूतुभ्यां पद्भ्यां भूः श्रोतयोर्दिशः। नाभ्याह्यभूतन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः सम्भवत् कामाद् ब्रह्मा पितामहः। क्रोधात् त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत। इदाग्निं वदनात्तुभ्यां पशवो मलसम्भवा। औषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओङ्कारस्त्वं वषट्कारो वषट्त्वं च स्वधा सुधा। स्वाहाकार नमस्तुभ्यां अन्धकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा। सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुषा यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिनी। सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादि ब्रह्मरूपधृक्। परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च। बुद्धिस्त्वमपि बोधश्च बोधस्त्वं च नमोऽस्तु ते। होता होमस्य हव्यं च हूयमानस्य हव्यवाट्। पाता पोता च पूतस्य पावनीयश्च ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च। हर्ता नेता च नीतिश्च पूज्योऽग्न्यो विश्वधार्यसि। सृक्स्रवोपरधामासि कपालो लोखलो रणिः। यज्ञपात्रारणेयस्त्वम् एकधा बहुधो त्रिधा। यज्ञस्त्वं यज्ञमानस्त्वम् ईड्यस्त्वमसि याजकः। ज्ञात्वा ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगस्य योगी च गतिर्मोक्षो धृतिः सुखं। योगाङ्गानि त्वमीशानः स्वर्गस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा। दीक्षा त्वं त्वं पुरोडा सस्त्वं पशुः पशुवाह्यसि। गुह्यो धाता च परमः शिवो नारायणस्तथा। महाजनो निरयनः सहस्राकेन्दुरूपवान्। द्वादशारोऽथ षणाभिस्त्रिव्यूहो द्युगस्तथा। कालचक्रो भवानीशु नमस्ते पुरुषोत्तमा। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः। नरेश्वरोऽथ ब्रह्मेशः सूर्येस्त्वं नमोऽस्तु ते। अश्ववक्त्रो महामेधा शम्भुः शुक्रः प्रभञ्जनः। मित्रावर्णमूर्तिस्त्वमूर्तिरनघः परः। प्राङ्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः। त्वमूर्धकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उत्पातकः तथा। अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुनि। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातु रुद्रः पापवशात् ततः। एतत्पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरे प्रसिद्धैः। पुलस्त्य उवाच नमस्तेऽस्तु जगन्नाथ देवदेव नमोऽस्तु ते। वासुदेव नमस्तेऽस्तु बहुरूप नमोऽस्तु ते। एकशृङ्ग नमस्तुभ्यां नमस्तुभ्यां वृषाकपे। श्रीनिवास नमस्तेऽस्तु नमस्ते भूतभावना। विश्वक्षेण नमस्तुभ्यां नारायण नमोऽस्तु ते। ध्रुवध्वज नमस्तेऽस्तु सत्यध्वज नमोऽस्तु ते। यज्ञध्वज नमस्तुभ्यां धर्मध्वज नमोऽस्तु ते। तालध्वज नमस्तेऽस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तमा। नमो जयन्त विजया जयानन्ता पराजिता। कृतावर्त महावर्त महादेव नमोऽस्तु ते। अनाद्याद्यन्तमध्यान्ता नमस्ते पद्मजा प्रिया। पुरञ्जय नमस्तुभ्यां शत्रुञ्जय नमोऽस्तु ते। शुभाञ्जय नमस्तेऽस्तु नमस्तेऽस्तु धनञ्जय। सृष्टिगर्भ नमस्तुभ्यां शुचिस्रवः पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभ नमस्तुभ्यां महानाभ नमो नमः। वृष्टिमूलमहामूला मूलावास नमोऽस्तु ते। धर्मावास जलावासा श्रीनिवास नमोऽस्तु ते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यां कालाध्यक्ष नमोऽस्तु ते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधरा। वनमालाधर हरि नमस्ते धरणीधरा। अर्चिषेण महासेना नमस्ते सुपुरुष्टुता। बहुकल्प महाकल्पा नमस्ते कल्पनामुखा। सर्वात्मन् स्वर्ग विभु विरञ्चे श्वेतकेशवा। नीलरक्त महानीला अनिरुद्ध नमोऽस्तु ते। द्वादशात्मक कालात्मन् समात्मन् परमात्मका। व्योमात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते। हरिकेशा महाकेशा गुडाकेश नमोऽस्तु ते। मुञ्जकेश हृषीकेशा सर्वनाथ नमोऽस्तु ते। सूक्ष्मस्थूल महास्थूला महासूक्ष्मशुभङ्करा। श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते। कुशेशय नमस्तेऽस्तु पद्मेशय जलेशया। गोविन्द प्रीतिकर्ता च हंसपीताम्बरप्रिया। अधोक्षज नमस्तुभ्यां क्षीरध्वज जनार्दना। वामनाय नमस्तेऽस्तु नमस्ते मधुसूदना। सहर्षशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षणा। नमश्चार्थवशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन् विश्वसंभव विश्वरूप नमस्तेस्तु तत्तो विश्वं भूदिदं न्यग्रोधस्त्वं महाशाखस्त्वं मूलकुसुमार्चितः स्कन्दपत्राङ्कुरलता प्लवाय नमोऽस्तु ते। मूलं ते ब्राह्मणा ब्रह्मान् स्कन्धस्ते क्षत्रिया प्रभो वैश्या शाखादलं शूद्रा वनस्पते नमोऽस्तु ते। ब्राह्मणाः साग्नयो वक्त्रा दोर्दण्डाशायुधा नृपा पार्श्वाद्विशस्योर्युगाञ्जाताः शूद्राश्च पादतः नेत्राद्भानुर्भूतुभ्यां पद्भ्यां भूः स्रोतयोर्दिशः नाभ्या ह्यभूतन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः सम्भवत् कामाद् ब्रह्मा पितामहः क्रोधात् त्रिनयनो रुद्रः शीर्ष्णोर्द्योः समवर्तत इदाग्निं वदनात्तुभ्यां पशवो मलसंभवा औषध्यो श्रोमसम्भूता विराजस्त्वं नमोऽस्तु ते। पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते। ओङ्कारस्त्वं वषट्कारो वषट्त्वं च स्वधा सुधा स्वाहाकार नमस्तुभ्यां अन्धकार नमोऽस्तु ते। सर्वाकार निराकार वेदाकार नमोऽस्तु ते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुषा यज्ञभागभुजे नमः। नमः सहस्रधाराय शतधाराय ते नमः। भूर्भुवः स्वः स्वरूपाय गोदायामृतदायिनी सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः। ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादि ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते। विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोधश्च बोधस्त्वं च नमोऽस्तु ते। होता होमस्य हव्यं च हूयमानस्य हव्यवाट् पाता पोता च पूतस्य पावनीयस्य ॐ नमः। हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नीतिश्च पूज्योऽग्न्यो विश्वधार्यसि। सृक्स्रवो परधामासि कपालो लोखलो रणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधो त्रिधा यज्ञस्त्वं यज्ञमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञात्वा ज्ञेयस्तथा ज्ञानं ध्येयो ध्यातासि चेश्वरः। ध्यानयोगस्य योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः स्वर्गस्त्वं नमोऽस्तु ते। ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडा सस्त्वं पशुः पशुवाह्यसि गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्राकेन्दुरूपवान् द्वादशारोऽथ षणाभिस्त्रिव्यूहो द्युगस्तथा कालचक्रो भवानीषु नमस्ते पुरुषोत्तमा। पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेशः सूर्येस्त्वं नमोऽस्तु ते। अश्ववक्त्रो महामेधा शम्भुः शुक्रः प्रभञ्जनः मित्रावर्णमूर्तिस्त्वमूर्तिरनघः परः। प्राङ्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः। त्वमूर्धकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते। महापातकः त्वं च उत्पातकः तथा अनीशः सर्वपापेभ्यस्त्वामहं शरणं गतः। इत्येतत्परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुनि। केशवस्याग्रतो गत्वा स्नात्वा तीर्थे सितोदके उपशान्तस्तथा जातु रुद्रः पापवशात्ततः। एतत्पवित्रं त्रिपुरग्नभाषितं पठन्नरो विष्णुपरो महर्षि विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरे प्रसिद्धैः।